रूपमाग्रापयामि दीपं दर्शयामि दुपदीपान्तरं शुद्धम् आचमनीयं समर्पयामि सम्भवितनारिकेलशकलानि निवेदयामि काश्मीरफलानि निवेदयामि परिहृत्या बाहुभ्या विष्णुहस्ताभ्यां माधवे पानीयं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि कण्ठे आचमनीयं समर्पयामि उपवासार्थं ताम्बूलं समर्पयामि आनन्दयान् देहानि अपूर्ववीराञ्जलिं सुन्दरसजामि परिष्काराय मङ्गलो समर्पयामि सिद्धागमनीयं समर्पयामि नमस्करोमि सुदर्शनमहाज्वाला कोटिसूर्यसमप्रभा मे देव विष्णोर्मार्गं प्रदर्शयाच्चक्राय विद्महे सहस्राराय धीमहि शक्रं प्रचोदयात् पुष्पयागाख्ये कर्मणि यजमानस्य सकल कार्य निर्विघ्नता परिसमाप्तित्यर्थं लोकक्षेमार्थं दीन संरक्षणार्थं अस्मिन् ग्रामे स्थित ओम केशवाय नमः ओम नारायणाय नमः ओम माधवाय नमः ओम गोविन्दाय नमः ओम विष्णवे नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम विश्वस्मै नमः ओम विष्णवे नमः ओम शक्काराय नमः ओम भूतभव्य भवत्प्रभवे नमः ओम भूतकृते नमः ओम भूतकृते नमः ओम भावाय नमः ओम भूतात्मने नमः ओम भूतभावाय नमः ओम भूतात्मने नमः ओम परमात्मने नमः ओम मुक्तानां परमागतये नमः ओम अव्ययाय नमः ओम पुरुषाय नमः ओम साक्षिणे नमः ओम क्षेत्रज्ञाय नमः ओम अक्षराय नमः ओम योगानन्दाय नमः ओम योगविदान्नेत्रे नमः ओम प्रधानपुरुषेश्वराय नमः ओम नारसिंहपुरुषे नमः ओम श्रीमते नमः ओम केशवाय नमः ओम पुरुषोत्तमाय नमः ओम सर्वस्मै नमः ओम सर्वाय नमः ओम शिवाय नमः ओम स्थानवे नमः ओम भूतापजे नमः ओम नव्याय नमः अध्यक्षाय नमः ओम धर्माध्यक्षाय नमः ओम कृताकृताय नमः ओम जिगरात्मने नमः ओम चतुर्व्यूहाय नमः ओम चतुर्दंष्ट्राय नमः ओम चतुर्भुजाय नमः ओम भ्राजिष्टवे नमः ओम भोजनाय नमः ओम भोक्त्रे नमः ओम सहिष्णवे नमः ओम जगदारिजाय नमः ओम अनघाय नमः ओम विजयाय नमः ओम जयत्रे नमः ओम विश्वयोनये नमः ओम पुनर्वसवे नमः ओम उपेन्द्राय नमः ओम वामनाय नमः ओम प्रांशवे नमः ओम मोहाय नमः ओम सुतये नमः ओम भूजिताय नमः ओम अतीन्द्राय नमः ओम संग्रहाय नमः ओम सत्याय नमः ओम सुदात्मने नमः ओम नयाय नमः ओम यमाय नमः ओम वेद्याय नमः ओम वैद्याय नमः ओम सदा योगिने नमः ओम वीरग्ने नमः ओम माधवाय नमः ओम मदवे नमः ओम अतीन्द्रजाय नमः ओम महामायाय नमः ओम महोत्साहाय नमः ओम महाबलाय नमः ओम महाबुद्धये नमः ओम महावीर्याय नमः ओम महाशक्तये नमः ओम महाजुतये नमः ओम हरिर्देशिमुखे नमः ओम मेयात्मने नमः ओम श्रीमते नमः ओम महाकृते नमः ओम महेशासाय नमः ओम महीभद्रे नमः ओम महीभद्राय नमः ओम श्रीनिवासाय नमः ओम सदागतये नमः ओम अनिरुद्धाय नमः ओम सदानन्दाय नमः ओम गोविन्दाय नमः ओम गोविदां पतये नमः ओम मरीचये नमः ओम धवनाय नमः ओम हंसाय नमः ओम सुपर्णाय नमः ओम भुजगोत्तमाय नमः ओम हिरण्यलाभाय नमः ओम सुपदये नमः ओम वसुपदये नमः ओम प्रजापतये नमः ओम पद्मनाभाय नमः ओम
अमृत्यवे नमः ओम सदृशे नमः ओम सर्वदृशे नमः ओम सिंहाय नमः ओम श्रीरामचंद्र परब्रह्मणे नमः ओम आजने देवराजने धूपारोहन्त पुष्पणेः रास्य पुण्डरीकानि समुद्रस्य गृहादिमे नानाविध परिमलपत्र पुष्पाक्षत पूजां समर्पयामि सुपरिमल धूपाग्रापयामि वाद्यं कीर्तन పూజలందరూ చేసేదే పుష్పయాగము ఆజీనర్జునుడు చేసినదే పుష్పయాగము పూజలందరూ చేసేదే పుష్పయాగము ఆజీనర్జునుడు చేసినదే పుష్పయాగము పూజలందరూ చేసేదే పుష్పయాగము మొదలా శ్రీ సతి చేతి మోహన కమలమే పొదలా నీకెప్పుడును పుష్పయాగము మొదలా శ్రీ సతి చేతి మోహన కమలమే పొదలా నీకెప్పుడును పుష్పయాగము గుదిగొనమిమ్మిద్దరి గూడించే మరువిరులు सुप्रसन्नाय नमः ओम प्रसादात्मने नमः ओम सुप्रसादाय नमः ओम विश्वदृशे नमः ओम विश्वात्मने नमः ओम विश्वकर्मणे नमः ओम विश्वनेत्रे नमः ओम प्रोज्ज्वलाभिरजिताय नमः ओम महादेवने नमः ओम यज्ञभोक्त्रे नमः ओम महादेवे नमः ओम रुद्राय नमः ओम सर्वात्मकाय नमः ओम शान्तमूर्तये नमः ओम त्रिनाम्ने नमः ओम लक्ष्मीपतये नमः ओम विभवे नमः ओम सत्यत्रे नमः ओम सत्कृताय नमः ओम साधवाय नमः ओम साधवे नमः ओम जगदवे नमः ओम नारायणाय नमः ओम नराय नमः ओम असंख्येयाय नमः ओम अप्रमेयात्मने नमः ओम विशिष्टाय नमः ओम शिष्टकृते नमः ओम सुधये नमः ओम दष्टास्त्रकृते नमः ओम सिद्धिदाय नमः ओम सिद्धिसङ्कल्पाय नमः ओम उषाहिने नमः ओम वृषभारूढाय नमः ओम वृषभाय नमः ओम विष्णवे नमः ओम वृषवर्मणे नमः ओम वृषोधराय नमः ओम वर्धनाय नमः ओम वर्धमानाय नमः ओम विवर्धनाय नमः ओम विवर्धाय नमः ओम सुरसागराय नमः ओम सुभजाय नमः ओम दुर्दर्शाय नमः ओम माध्वने नमः ओम महेन्द्रकाय नमः ओम वासुदाय नमः ओम मधुवे नमः ओम नैकरूपाय नमः ओम बृहद्रूपाय नमः ओम विष्टाय नमः ओम प्रकाशनाय नमः ओम बुद्धाय नमः ओम दस्ताक्षराय नमः ओम मन्त्राय नमः ओम चन्द्रांशवे नमः ओम भास्करोद्दीपये नमः ओम प्रकाशनाय नमः ओम भानवे नमः ओम श्रीबिन्दवे नमः ओम गणेश्वराय नमः ओम औषधाय नमः ओम जगत्सेतवे नमः ओम सत्यकर्मगणाक्रमाय नमः ओम भूताभव्यभवन्नागाय नमः ओम भावनाय नमः ओम पवनाय नमः ओम पावनाय नमः ओम अनलाय नमः ओम कामत्वे नमः ओम कामकृते नमः ओम कान्ताय नमः ओम कामाय नमः ओम कामप्रदाय नमः ओम प्रभवे नमः ओम युधादिकृते नमः ओम श्री रामचंद्र परब्रह्मणे नमो नमः ओम अर्चत प्रार्थत प्रजमेधासो अर्चदाचन्दपुत्रगा उदपुर अन्नदृष्ट्वर्चदार्चत प्रार्थत श्री पट्टाभिरामेन्द्र स्वामिने नमः ओम नानाविध परिमलपत्र पुष्पाक्षत पूजां समर्पयामि सुपरिमल धूपमाग्रापयामि ओम मूर्धानं वाद्यं कीर्तनं मूर्धानं दिवो अरदिं पृथिव्यां
పొరలి అలమేల్ మంగ తురుమున విరులే నీకు పొరటి విష్ణాయ నమః విష్ణాయ నమః సికందినే నమః నహుజాయ నమః వృషాహినే నమః క్రోధినే నమః క్రోధగత్రే నమః విశ్వాహనే నమః మహాద్రాయ నమః వజ్జుదాయ నమః ప్రజాయ నమః ప్రాణాయ నమః ప్రాణాయ నమః వాసవానుజాయ నమః వానరయ నమః దిష్టానాయ నమః ప్రవర్తాయ నమః ప్రతిష్ఠితాయ నమః స్కందాయ నమః స్కందధరాయ నమః దుర్యాయ నమః వరదాయ నమః వాయువాహనాయ నమః వాసుదేవాయ నమః బృహద్భానవే నమః మహాదేవాయ నమః పురందరాయ నమః అశోకాయ నమః దారణాయ నమః దారాయ నమః వసూరాయ నమః సూరజయ నమః జలేశ్వరాయ నమః అనుకూలాయ నమః సర్వర్తనాయ నమః పద్మనే నమః పద్మాయ విష్ణాయ పద్మనిభేక్షణాయ నమః పద్మనాభాయ నమః పద్మగర్భాయ నమః వరందక్షాయ నమః జలేవృదే నమః మహద్దజయ నమః వృద్ధాయ నమః వృద్ధాత్మనే నమః మహాక్షాయ నమః గరుడధ్వజాయ నమః తులాయ నమః శరభాయ నమః భీమాయ నమః సమయజ్ఞాయ నమః హరిహరే నమః సర్వలక్షణలక్ష్మ్యాయ నమః లక్ష్మీపదే నమః సమితింజయాయ నమః విక్షరాయ నమః రోహితాయ నమః మార్గాయ నమః హేతమే నమః దామోదరాయ నమః సహాయ నమః మహీధరాయ నమః మహాభాగాయ నమః మేఘపదే నమః వికాసనాయ నమః ఉత్తమాయ నమః క్షోణాయ నమః దేవాయ నమః శ్రీగర్భాయ నమః పరమేశ్వరాయ నమః కారణాయ నమః కరుణాయ నమః గత్రే నమః విగత్రే నమః గహనాయ నమః గుహాయ నమః యుజాజాయ నమః వ్యవస్థానాయ నమః స్థానాయ నమః వరదాయ నమః స్థానాయ నమః ధుమాయ నమః తుష్టాయ నమః పుష్టాయ నమః సుభేక్షణాయ నమః రామాయ నమః విరాయ నమః విరాయ నమః మార్గాయ నమః వేయాయ నమః వేయాయ నమః అనయాయ నమః శ్రీరామచంద్ర బ్రహ్మణే నమో నమః అర్చన ప్రార్చన ప్రతిమేధాసో అర్చనార్చన తత్ప్రగామవర్ణ దృష్టివార్చనార్చన నానావిధ పరివర్త పుష్పాక్షర పూజాం సమర్పయామి సుపరిమళ ఏకదా బ్రహ్మణి ఏకదేవాయ స్థలయో రాధాయి జయ ఇడుగొండవాడ వెంకటరమణ గోవింద జయ శ్రీరామ్ ఆధారిహ ప్రాణానాయజ్ఞ పూర్వ సంకల్ప అదోత్తాయ నమః వరదనే నమః వసుదర్శనాయ నమః కాలాయ నమః పరమేశ్వరే నమః పరిగ్రహాయ నమః ఉగ్రాయ నమః సంవత్సరాయ నమః దక్షాయ నమః విశ్వవాయ నమః విశ్వలక్షణాయ నమః ఉస్తారాయ నమః ఉస్తారతానాయ స్థావర స్థానవే నమః ప్రమాణాయ నమః బీజాయ నమః వయాయ నమః వర్ధాయ నమః అనర్ధాయ నమః మహాకోశాయ నమః మహాభాగాయ నమః మహాధరాయ నమః అరవిందాయ నమః ముస్తవిష్ఠాయ నమః భువే నమః ధర్మయూపాయ నమః మహాముఖాయ నమః నక్షత్రయ నమః నక్షత్రమే నమః శివాయ నమః క్షమాయ నమః కామాయ నమః సమీహనాయ నమః యజ్ఞాయ నమః విజ్యాయ నమః మహేజ్యాయ నమః కర్తవే నమః సత్రాయ నమః సాంగతయే నమః సర్వదర్శనే నమః విముక్తాత్మనే నమః సర్వజ్ఞాయ నమః జ్ఞానవత్తమాయ నమః సమృద్ధాయ నమః సుగాయ నమః సూక్ష్మాయ నమః సుఘోషాయ నమః సుగదాయ నమః సుహృదే నమః మనోహరాయ నమః వజ్రక్రోధాయ నమః వీరవాగమే నమః విదారణాయ నమః స్థాపనాయ నమః స్ఫురణాయ నమః వ్యాపినే నమః వైగాత్మనే నమః వైగధర్మగురుదే నమః వత్సలాయ నమః వత్సలాయ నమః వత్సినే నమః రత్నగర్భాయ నమః ధనేశ్వరాయ నమః గరుతే నమః ధర్మగురుదే నమః ధర్మణే నమః వాసుదే నమః వసదే నమః మోక్షదాయ నమః అక్షరాయ నమః అవిజ్ఞాత్రే నమః మహంతాంతమే నమః విద్రాత్రే నమః కృతలక్షణాయ నమః గమస్తేమయే నమః వసస్తాయ నమః భోగమహేశ్వరాయ నమః ఆదిదేవాయ నమః మహాదేవాయ నమః దేవేశాయ నమః దేవపుత్రమే నమః ఉత్తరాయ నమః గోపే నమః గోత్రే నమః జ్ఞానగమ్యాయ నమః పురాతనాయ నమః శరీరమృతే నమః ఓం భోక్త్రే నమః ఓం శ్రీరామచంద్ర పరబ్రహ్మణే నమో నమః నానావిధ పరిమళవత్ర పుష్పాక్షర పూజాం సమర్పయామి సుపరిమళ ధూమాగ్రాపయామి వాద్యం ఓం మూర్ధాన దివోవర్ణ సుజాయ ఈశ్వరాయ భగాయ మంగళం రోషే మహనీయగుణాత్మనే చక్రవర్తిదనోజాయ సార్వభౌమాయ మంగళం మంగళాయ సకలాయ పురోగమి సర్వైస్తపూర్వై రాజాయ వీరకులాయాస్తు మంగళం జై బోల్ రాజా రామచంద్ర భగవానుకి ఏడుగొండలవాడ వెంకటరమణ గోవింద ఆచార్య ప్రాణానాజన్య పూర్వ సంకల్ప ద్వాదశానాథ మధ్య పంచమ అనంతాయ నమః అంతకాయ నమః మజాయ నమః మహారహాయ నమః స్వాహాభ్యాయ నమః వజుదామిత్రాయ నమః నమోనాయ నమః ఆనందాయ నమః నందనాయ నమః వనందాయ నమః సత్యధర్మణే నమః త్రివిక్రమాయ నమః మహాశ్రయ కపిలాభ్యాయ నమః గురురత్నాయ నమః వేదపే నమః త్రిపదాయ నమః వంద్రదానిక్షాయ నమః మహాశృంగాయ నమః వంద్రదాంతాయ నమః ప్రదాంతకృతే నమః మహావరాహాయ నమః గోవిందాయ నమః సేనాయ నమః కనగాంగృతే నమః ముఖ్యాయ నమః వీరాయ నమః ఘనాయ నమః గుప్తాయ నమః చక్రధరాయ నమః వరదే నమః వదవాంగాయ నమః వజిష్ఠాయ నమః పుష్టాయ నమః వరుణాయ నమః గహనాయ నమః వరుణాయ నమః వరుణాయ నమః ముక్షాయ నమః పుష్కరాక్షాయ నమః మహామణవే నమః
सप्तमादि नमः उदत्वने नमः खण्डपर्शे नमः दारुणादि नमः द्रविणप्रदादि नमः दिवस्पृशे नमः सर्वदृश्यादि नमः वायुस्पृशे नमः योर्यादि नमः प्रजाम्ने नमः सामगादि नमः साम्ने नमः निर्वाणादि नमः भेषजादि नमः भिषजे नमः संन्यासकृते नमः समादि नमः आन्तादि नमः जान्तादि नमः शाक्ये नमः बालादिनादि नमः शुभाङ्गादि नमः शान्तिदादि नमः सृष्टादि नमः गोदादि नमः गोलेशादि नमः गोहतये नमः गोमतये नमः गोत्रे नमः पुरुषभाक्षादि नमः वृषभादि नमः वृषप्रजादि नमः वनिवर्तने नमः निवृत्तात्मने नमः वनिवृत्तादि नमः योधादि नमः महादेवे नमः सञ्चयत्रे नमः क्षेमादि नमः क्षेमकृते नमः शिवादि नमः श्री महाविष्णवे नमः श्री रामचन्द्र ब्रह्मणे नमो नमः नानाविध परिमल भद्र पुष्पाक्षर पूजां समर्पयामि सुपरिमल लक्ष्मी वेंकटरमण गोविंद गोविंद आयसे नमः श्रीमते नमः लोकात्रयासुजाय नमः संगाय नमः संगाय नमः जनानंदाय नमः वंदने नमः ज्योतिर्गणेश्वराय नमः वेदात्मने नमः विधेयात्मने नमः सत्कीर्तने नमः जन्मसंसदाय नमः मुदीरणाय नमः सर्वदस्य कृषे नमः वरीशाय नमः शाश्वतस्थिराय नमः भूषयाय नमः भूषणाय नमः भूतये नमः विशोगाय नमः शोकनाशकाय नमः विष्णुने नमः मच्चिदाय नमः कुम्भाय नमः विशुद्धात्मने नमः विशोधनाय नमः निरुद्धाय नमः अप्रतिरथाय नमः प्रद्युम्नाय नमः वेदविक्रमाय नमः कालने विनिघ्ने नमः वीराय नमः शौरवे नमः सूरजनेश्वराय नमः त्रिलोकात्मने नमः त्रिलोकेशाय नमः मंगेशमाय नमः मंगेशिन्ने नमः हरये नमः कामदेवाय नमः कामबालाय नमः कामिने नमः कान्ताय नमः कृताय नमः कृतागमाय नमः अनिर्देश्य बहुषे नमः विष्णवे नमः वीराय नमः अनन्ताय नमः धनञ्जयाय नमः ब्रह्मण्याय नमः ब्रह्मकृते नमः ब्रह्मणे नमः ब्राह्मणे नमः ब्रह्माय नमः ब्रह्मविवर्धनाय नमः ब्रह्मविदे नमः ब्राह्मणाय नमः ब्रह्मिणे नमः ब्रह्मज्ञाय नमः ब्राह्मणप्रजाय नमः महाक्रमाय नमः महाकर्मणे नमः महादेवने नमः महोराय नमः महाकर्मणे नमः महायज्ञने नमः महायज्ञाय नमः महाविदे नमः कव्याय नमः स्तोत्रयाय नमः स्तोत्राय नमः स्तुतये नमः स्तोत्रे नमः पूर्णाय नमः नप्रजाय नमः पुण्याय नमः पुण्यवेत्रये नमः अनामयाय नमः मनोजमाय नमः तीर्थगणाय नमः वसूरेतसे नमः वसुप्रदाय नमः वासुदेवाय नमः वसवे नमः वसुभरसे नमः हविषे नमः हविषे नमः सत्पतये नमः सत्पतये नमः सत्पताय नमः हेरये नमः भागविक्रमाय नमः गृहाम् श्रीरामचन्द्र ब्रह्मणे नमो नमः अच्युतप्रार्चित प्रजमेधासो अच्युतान्तं कीर्तमन्त्रकामदवरण्यं दृष्ट्वार्चिताच्युतप्रार्चत नानाविध परिमल पत्र पुष्प अक्षत पत्र पूजां समर्पयामि सुपरिमल धूपमाग्रापयामि भजन्त्रिवाद्यम् ओम आजने देवराजने दुर्वारोहं पुष्पणैः पदस्य मण्डलीकानि समुद्रस्य गृहादिमे वाद्यम् धूपमाग्रापयामि दीपसन्दर्पयामि दीपानां वृताजमणीं दोपयामि लाभां कुर्वैद्यम् सगिनल मंच
శంఖపు పూతల పరిమళము వెంకటపతిపై వెలుగులు నిసేను సంకుమనంబుల సాగర వెంకటపతిపై द्वादशाराधनमध्ये सप्तमाराधनानन्तरम् अष्टमाराधनाख्यं कर्मदृश्यमङ्गल्प्या ध्यायामि ध्यानम् अनेकात्मने नमः ओम अव्यक्ताय नमः ओम सतमूर्तये नमः ओम सदारणाय नमः एकस्मै नमः सदाय नमः ओम काय नमः ओम पुष्पे नमः पुष्पे नमः भगवन्तमाय नमः ओम लोकान्तवे नमः ओम लोकनाथाय नमः माधवाय नमः ओम भक्तवत्सलाय नमः ओम सुवर्णवर्णाय नमः ओम हेमाङ्गाय नमः ओम वराङ्गाय नमः ओम सिन्धराङ्गते नमः ओम वेदज्ञे नमः ओम विषमाय नमः ओम सौम्याय नमः ओम गुणार्थे नमः अचलाय नमः ओम जलाय नमः ओम अमानये नमः ओम मानदाय नमः ओम मान्याय नमः ओम लोकस्वामने नमः ओम लोकद्रुवे नमः ओम सुमेधवे नमः ओम मेधवाय नमः ओम धन्याय नमः ओम सत्यमेधवे नमः ओम धनाधनाय नमः ओम तेजोपुरुषाय नमः ओम युधिधराय नमः ओम सर्वशस्त्रप्रदामराय नमः ओम निग्रहाय नमः ओम निग्रहाय नमः ओम एकशृङ्गाय नमः ओम विदाकृताय नमः विद्रुमोत्तजे नमः विद्रुवागवे नमः ओम चित्रव्यूहाय नमः विद्रुगवे नमः विदात्मने नमः विद्रुवागवे नमः विद्रुवेदाय नमः ओम वेगपदे नमः ओम मोहमत्ताय नमः परिवृत्तात्मने नमः दुर्गाय नमः ओम दुर्विक्रमाय नमः दुर्लभाय नमः दुर्गाय नमः दुराय नमः ओम दुर्गाय नमः दुरावासाय नमः दुरारिक्ष्ये नमः शुभाङ्गाय नमः लोकसारङ्गाय नमः वन्दे नमः बन्धुवर्धनाय नमः ओम इंद्रकर्मणे नमः महाकर्मणे नमः कृतकर्मणे नमः कृताकर्माय नमः भवाय नमः सुन्दराय नमः सुराय नमः रत्नाभाय नमः उद्रोधनाय नमः वासवानजाय नमः अर्घाय नमः सिंहे नमः धियन्ताय नमः सर्वविद्ये नमः श्रीरामचन्द्र ब्रह्मणे नमो नमः नानाविध परिमलपत्रपुष्पाञ्चतपूजां समात्पाजामि सुपर्वीण्मालधूमाग्रणापजामि ओम मूर्धानन्दिको अरविं पृथिव्यावैश्वानरवृताय यादवन्तिं ठाकुरं सम्राजमतिन्द्राणामासन्नापात्रं गमयन्त देवाः धूमाग्रणापजामि पूर्व संकल्प प्रकारेण ओम सप्तवाहनाय नमः अमूर्तये नमः ओम अनगाय नमः ओम चिद्याय नमः मणिपुरे नमः भजनाथगाय नमः अनले नमः भवते नमः दुर्गाय नमः स्थूलाय नमः गौराय नमः गुणाय नमः महते नमः अदुर्गाय नमः दुर्गाय नमः स्वास्थ्याय नमः भागवंशाय नमः वंशवर्धनाय नमः भारप्रदे नमः ओम दुर्गाय नमः योगिने नमः योगीशाय नमः भगवाय नमः श्रमाय नमः सपनाय नमः क्षमाय नमः सुपर्णाय नमः भाजुवाहनाय नमः धनुर्धराय नमः धनुर्भेदाय गन्धाय नमः इंद्रे नमः भगवाय नमः पराजिताय नमः सर्वहाय नमः निजत्रे नमः निजामजाय नमः वृदाय नमः युमाय नमः भक्तपदे नमः सात्विकाय नमः भक्त्याय नमः सत्यधर्मपराजिताय नमः पित्राजाय नमः प्रियारहाय नमः रहाय नमः प्रेमपदे नमः प्रीतिवर्धनाय नमः विहाय जगते नमः ज्योतिये नमः सूर्ये नमः हतुजे नमः शिवे नमः रमजे नमः विलोचनाय नमः सूर्याय नमः विक्रे नमः विलोचनाय नमः वनन्ताय नमः होता भुजाय नमः भोक्त्रे नमः वसुपदाय नमः एकजाय नमः अग्रजाय नमः निर्विघ्नाय नमः सदा वर्षणे नमः ओम लोकाधिष्ठाय नमः ओम अद्भुताय नमः सदातनाय नमः सदातनाय नमः कपिलाय नमः कपिले नमः कपाय नमः कर्तये नमः कर्तये नमः ओम कृष्णाय नमः नीलवर्णाय नमः ओम श्रीरामचन्द्र परब्रह्मणे नमो नमः ओम नानाविध परिमलपत्रपुष्पाञ्चतपूजां समर्पयामि अर्चित प्रार्चित प्रजमेधा समर्चिता चन्द्रप्रगा कृता कृष्ण जटार्चन प्रार्चना जनापयामि ओम मूर्धानन्दवर्धपुरव्यावै ईश्वरनरमृताय आरभक्तिं कवितो सम्राज्यं नायकं राम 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 नाम तारकं रामकृष्ण वासुदेव भक्तिमुक्तिदायकं जानकी मनोहरं सर्वलोकनायकं जानकी मनोहरं सर्वलोकनायकं शङ्करादिसेव्यमान पुण्यनाम कीर्तनं
आचार्यः प्राणाराजन्यः पूर्वसङ्कल्पितप्रकारेण नवम आराधनानन्तरं दशम आराधनाख्यं कर्म करिष्येदं गल्प्यात् ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नगलितहेमरे सिंहासनं नमस्पयामि हस्तयोः भजामो नमः वदिगस्वाय नमः गवीरात्मने नमः गवीरात्मने नमः वदीशाय नमः व्यादिशाय नमः विशाय नमः भूर्भुवाय नमः लक्ष्मे नमः लक्ष्मे नमः कृष्णे नमः वीराय नमः रुद्रांगदाय नमः जन्मदे नमः जगज्जन्मादिलीलाय नमः भीमाय नमः भीमपराक्रमाय नमः आधारनिलयाय नमः धात्रय नमः पुष्पहासाय नमः प्रजागराय नमः उद्भगाय नमः प्रजादाराय नमः प्राणाय नमः प्रणवाय नमः प्रणाय नमः प्रमाणाय नमः प्राणनिलयाय नमः प्राणभृतय नमः प्राणजीवनाय नमः तत्त्वाय नमः तत्त्वविदे नमः एकत्वै नमः एकात्मने नमः जन्म मृत्यु जरादिगाय नमः भूर्भुवस्पस्तराय नमः ताराय नमः सवित्रे नमः प्रपितामहाय नमः यज्ञाय नमः यज्ञपदये नमः यज्ञिने नमः यज्ञांगाय नमः यज्ञवाहनाय नमः यज्ञभृतये नमः यज्ञकृते नमः यज्ञे नमः यज्ञभुजे नमः यज्ञसाधनाय नमः यज्ञान्तकृते नमः यज्ञभुज्याय नमः वन्नाय नमः वन्नदाय नमः त्वयोनये नमः स्वयं जाताय नमः वैखानसाय नमः पाञ्चरात्रागमाय नमः सामगानाय नमः देवके नन्दाय नमः सुरस्त्रे नमः श्रीशाय नमः पावनाय नमः पापनाशकाय नमः पापनाशनाय नमः शङ्खभृते नमः नन्ददिने नमः चित्रुणे नमः शान्तिधन्वने नमः गदाधाय नमः नवाङ्गपाणवे नमः अक्षोभ्याय नमः अक्षमालाय नमः अक्षहन्त्रे नमः सर्वप्रहरणायुधाय नमः श्रीरामचन्द्रपरब्रह्मणे नमो नमः पुष्पाक्षरपूजां समर्पयामि अर्चित प्रार्चित प्रजमेधासो अर्चिताच्चन्दया उतपुरन्न दृष्टिवर्जिताचित प्राचितहिमाग्रभयामि गोध्यानं आञ्जनेय जीवनाम राजमन्त्ररूपकम् आञ्जनेय जीवनाम राजमन्त्ररूपकम् राम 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 नाम तारकम् रामकृष्ण वासुदेव भक्तिमुक्तिदायकम् राम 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 नाम तारकम् रामकृष्ण वासुदेव भक्तिमुक्तिदायकम् आचार्यः प्रणप्राणाराजन्य अस्यां शुभ्रज पूर्वसङ्कल्पितप्रकारेण द्वारधारामध्ये दशम आराधनानन्तरम् एकादश आराधनाख्यं कर्म करिष्येदङ्गव्याः ध्यायामि ध्यानं समर्पयामि आवाहयामि नवरत्नगलितहेमरे सिंहासनं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पावयोः पाद्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि औपचारिके स्नानमापोहश्चामि जन्मस्थानमूर्जैर्दादनान् आपोजैर्दादनः स्नानं समर्पयामि स्नानानन्तरं समर्पयामि वस्त्रं समर्पयामि ऊढमण्डलं परिकल्पयामि यज्ञोपवीतं समर्पयामि परिमलगन्धान् लेपयामि अदंस्तैः अक्षतैः पूजयामि फलं भवतु मे पुष्पैर्नमः ओम रामचंद्राय नमः ओम शाश्वताय नमः ओम राजीवलोचनाय नमः ओम श्रीमते नमः ओम राजेन्द्राय नमः ओम रघुपुंगवाय नमः ओम जानकीवल्लभाय नमः ओम जयित्राय नमः जिदामित्राय नमः ओम जनार्दनाय विश्वामित्रप्रियाय नमः ओम दान्ताय नमः ओम शरणत्राणत्राय नमः ओम वायुप्रभुतनाय नमः ओम वाग्गणे नमः ओम जमादे नमः ओम सत्यविक्रमाय नमः ओम सत्यवदाय नमः ओम वृद्धराय नमः ओम वनवदासीनाय नमः ओम कौसलेयाय नमः ओम खरकंसने नमः ओम विराजवल्लभाय नमः ओम विभीषण विद्रात्रे नमः ओम हरिकोदण्डकन्दनाय नमः ओम सत्यवाक्यभेत्रे नमः ओम दशग्रीवजोहराय नमः ओम जामवन्ति महागणपतिनाय नमः ओम नारकान्तकाय नमः ओम वेदान्तनाय नमः ओम वेदात्मने नमः ओम भवरोगस्य भेषजाय नमः ओम दूषणत्रिशिरोहन्त्रे नमः ओम त्रिमूर्तये नमः ओम त्रिगुणात्मकाय नमः ओम त्रिविक्रमाय नमः ओम लोकात्मने नमः ओम पुण्यकाय नमः ओम लोकरक्षणाय
जगत्रोगाय नमः जगमित्राय नमः जगद्गुरवे नमः वृक्षवाय नमः चित्रकोणमात्रजाय नमः देहत्रामराय नमः सुमित्रापुत्र देवराज नमः सर्वदेवाय देवाय नमः भगवान देवाय नमः मायापरिचहन्त्रे नमः महादेवाय नमः महाभुजाय नमः सर्वदेवसुताय नमः सौम्याय नमः ब्रह्मण्याय नमः मुनिसुताय नमः महादेवाय नमः महोदराय नमः सुग्रीवेक्षराय नमः सर्वपुण्याय नमः स्मृतिर्वाजनाशिनाय नमः आदिपुरुषाय नमः परमपुरुषाय नमः महापुरुषाय नमः पुण्यादजाय नमः दयासाराय नमः पुराणपुरुषोत्तमाय नमः श्रीमत्राय नमः विनवासने नमः पूर्वभाषणे नमः राघवाय नमः अनन्तगुणगम्भीराय नमः धीरोदात्तगुणोत्तमाय नमः मायावानुचारित्राय नमः महादेवाय पूजिताय नमः चितवारासय नमः सर्वदेवप्रदाय नमः हरदय नमः श्यामाय नमः सुन्दराय नमः सूराय नमः पीतमानवे नमः धनुर्धराय नमः सर्वयज्ञाधिपाय नमः विद्युते नमः वज्रामरणवर्जिताय नमः भीष्मरिष्टात्रे नमः सर्वामरणवर्जिताय नमः परस्मै नमः परमे ब्रह्मणे नमः सच्चिदानन्द विग्रहाय नमः परस्मै ज्योतिषे नमः परस्मै धाम्ने नमः पराकाशाय नमः परात्पराय नमः परेशाय नमः पारगाय नमः पाराय नमः सर्वव्यापकाय नमः परस्मै नमः श्रीरामचन्द्र परब्रह्मणे नमो नमः नानाविध परिमलपुष्पांशपूजां समर्पयामि सुपरिमला धूपमाग्रामयामि धूरसि धूरधूरधूरस्योस्मान् నల్లదివో శేషాచలము నిన్న దేవతల నిజవాసము ముంగిట నల్లదివో మూలనున్న ధనము ముంగిట నల్లదివో మూలనున్న ధనము బంగారు శిఖరాల బహు బ్రహ్మమయము అదివో అల్లదివో శ్రీహరివాసము 10,000 శేషుల పడగలమయము అదివో అల్లదివో శ్రీహరివాసము ఓం జగజ్జన్మాదిలీలాయ జగదానందహేతవే జగత్యక్షరనివాసాయ లక్ష్మీ నృసింహాయ మంగళం వేదవేదాంతవేజ్ఞాయ మేఘశ్యామలం మూర్తయే పుణ్యామోహనరుదాయ పుణ్యశ్లోకాయ మంగళం మంగళాభాషణవరే వదాచార్యోగమైః సర్వైశ్చ పూర్వైరాజార్యై దత్తురాజాస్తు మంగళం లక్ష్మీవేంకటరమణ గోవింద ఏడుగొండలవాడ వెంకటరమణ గోవింద జయ శ్రీరామ్ आचार्यः प्राणायाम्यः पूर्वसङ्गकृत पवित्रपाणिः प्राणायाम्यास्यां शुभतिथौ पूर्वसङ्गकृतकारेण द्वादशाराधना श्रीपुष्पयागाख्ये कर्मणि अधा द्वादश आराधनं करिष्ये ध्यायामि ध्यानं रामाय रामभद्राय प्रजाये नमः वरदाय नमः अवनीताये नमः रामाय नमः राक्षसान्तप्रकारण्ये नमः वर्तमुक्ताये नमः माधुरङ्गे नमः मैथिल्ये नमः भक्तदोषदाये नमः पद्माक्षदाये नमः वञ्जनेत्राये नमः वस्तुदास्ये नमः नृपस्वराये नमः वैकुण्ठालयाय नमः माये नमः श्रिये नमः मुक्तिदाये नमः कामपूर्ण्ये नमः वृतापदाये नमः हेमवर्णाय नमः मृगलाङ्गे नमः सुभाषिन्ये नमः कुशाम्बिकायै नमः वन्दिर्यदेव्याय नमः लोमात्रे नमः मनोहराय नमः भानुमद्वन्दितपादाय नमः मुक्ताय नमः केयूरारण्ये नमः अशोकवनस्ताय नमः तृणावनादिकमोहिन्ये नमः निवारणसुताय नमः सुप्रभे नमः सुकेश्ये नमः रसनाविदाय नमः रजोरूपाय नमः दशरथस्तुताय नमः चामरवीराय नमः सुमेधाधिपुत्रे नमः दिव्यरूपाय नमः त्रैलोक्यवामन्ये नमः अन्नपूर्णाय नमः महालक्ष्मे नमः नमः उद्दाय नमः सरस्वत्यै नमः शान्त्यै नमः उष्णे नमः अंशनाय नमः गौर्ये नमः मृगाय नमः अयोध्याय वासन्ये नमः वसन्तचेतनाय नमः गौर्ये नमः ज्ञानसन्तुष्टवानराय नमः रमानाभवद्रमिश्राय नमः हेमकुम्भजलराय नमः सुरात्रिराय नमः धृत्ये नमः काव्ये नमः स्मृत्ये नमः मेधाय नमः भावर्ये नमः लघुनराय नमः वरारोहाय नमः हेमकङ्कणमण्डिताय नमः श्रीरामसेवाय नमः रागमदोषिन्ये नमः द्विजपत्न्याच्युतनिजभुजाय नमः
रत्नदाराङ्गधारण्ये नमः ॐ रामवामाङ्गस्ताये नमः ॐ रामचन्द्रैकरञ्जन्ये नमः ॐ सरयूजलसङ्क्रीडकारण्ये नमः ॐ राममोहिन्ये नमः ॐ सुवर्णदुर्गाये नमः पुण्याये नमः ॐ पुण्यकीर्तये नमः ॐ कलावत्ये नमः ॐ कलकण्ठाये नमः ॐ कम्पुकण्ठाये नमः ॐ रम्भोरवे नमः ॐ गजगामिन्ये नमः ॐ रामार्पितमनाय नमः ॐ रामवन्दिताय नमः ॐ रामवल्लभाय नमः ॐ श्रीरामपादिज्ञाङ्काय नमः ॐ राम रामेति भाषिण्ये नमः ॐ रामपर्यङ्क शयाय नमः ॐ रामाङ्गृक्षालये नमः ॐ वराय नमः ॐ कामद्वेनसन्तुष्टाय नमः ॐ मातुल्लुण्डकरे दुताय नमः ॐ दीर्घचन्द्रसंस्थानाय नमः ॐ श्रीये नमः ॐ मूलिकासुरमर्धिन्ये नमः ॐ श्री सीतामहालक्ष्मी नमः ॐ श्रीदेव्ये नमः ॐ भूदेव्ये नमः ॐ नीलादेव्ये नमः ॐ गोदादेव्ये नमः ॐ अनन्दाय नमः ॐ गरुडाय नमः विश्वक्सेनाय नमः ॐ श्रीमत्करवरमणये नमः ॐ स्वाचार्येभ्यो नमः ॐ पूर्वाचार्येभ्यो नमः ॐ समस्त सपरिवाराय सर्वदिव्यमङ्गलविग्रहाय श्री सीता लक्ष्मण भरत शत्रुघ्न हनुमत् समेत श्रीभट्टाभिरामस्वामिने नमो नमः ॐ यस्ते मन्यो वीरद्वज्रवाजगभावोज पुष्यति विश्वामानसगो साख्यामदासमार्यन्तजाय दहस्कृतेन दहदादहस्कृता मन्यरिन्द्रो मन्युदेवासदेनो मन्युदहो तावरुणो जातवेदाः मन्युषायिनदेमानुषीर्यापाहिनो मन्योदपासादजोषाः अभिः मन्योदवसस्तमीयान्तपासायुजाविजाहि शत्रून् मित्रः वृत्रः तस्यः विश्वावधोन्याभारात्पन्नः कुंहिमन्यो विभूत्यो यास्वयं भूर्भामो विवादितः विश्वदर्शनिस्सहोरिस्सः वानस्मान् गोवित्ररासदेहि भागसन्नो भवेदस्मृतवक्रत्वाद्विशुद्धयतः तन्वामन्योऽग्रवृद्धिः लाहोस्वादनोर्भदेयागमेः अजते अस्मभुमे शरदां प्रादेजेन साहुरे विश्वराजः मन्यो वज्रन्नभिमामावर्तः वरस्योर्दभो ज्यामेः अभिप्रेहि विक्रदौभावेदा रुद्राणि जङ्गः भूमि जुहोमि रेदरणं मन्कोऽग्रौभावांशुषणरमामि भाव प्रजामन्यो शरदां सहर्षामर्षदामरत्पः दिग्देशवायुः संयानामित्रयन्तरोगिरोमाः अद्रियमन्यो द्विषदशहतेनानेन त्वमे होये हत्वायमित्रो गृहमेरो गौरवानोकृतोर्स्वाम् सहस्रमन्यो अभिमानपुष्पे रुजं वृणं प्रवृणं प्रेषत्रोणम् उग्रं दीपाजो नन्दारो रुद्रे वसीविसन्नैसयकृत्वम् एको महोनामशमञ्जगे जतो विषं विषं ज्यो लक्ष्मी गोविंद
विष्णोः परमं पदकं सदा पुष्कन्ति सूरयः दिवि एवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वापामायतनो यो अग्निरायतनं वेद ब्रह्मा भूर्भुवस्तु अनेकं विष्णुवेशनं निर्भवति यो वै विष्णुः यज्ञाय स्वाहा कृष्णाय स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि विष्णुप्रचोदयात् महादेव्यै च विद्महे विष्णुपत्नी च धीमहि लक्ष्मी प्रचोदयात्